श्रीपूर्णबोधगुरुतीर्थपजोद्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ति पूर्वोत्तरामिततरङ्गजरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सु सत्त्वनीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरिदमो विमलीकरोतु श्रीराघवेन्द्रः सकल प्रदाता स्वपादकम् च ध्वज भक्तिमद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽभतु माम् सदाजम् श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्ध समस्त सम्पत् देवस्वभावो दिविजद्रुमोजमिष्टप्रदोमे सततम् स भूजात् भव्यस्वरूपो भव दुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेय महाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तान दत्त्वा शरीरोत्थसमस्तदोषान्हत्वा सनो व्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयसुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगदाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितोऽग्रहमहापापहस्तत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुभागितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनन्दुरितगानननगावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भवदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो ज्ञानभक्तिसुपुत्रायुर्यश श्रीपुण्यवर्धनः प्रतिवादिजगस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीषः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्ति संशजापस्मृतिक्षजाः तन्द्राकम्पवचष्टौङ्ख्यमुखा ये चेन्द्रियोद्भवाः दोषास्तेनाशभायान्ति राघवेन्द्रप्रसादतः ओम् श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यविष्टार्थास्युर्नसंशजयः हन्तु नष्टका जा जान् दोषादात्मात्मीय जा सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्र के नित्यम् प्रार्थनाम् यः करोति सः इहामुत्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशाः श्रीमध्वमदुग्धाचन्द्रोऽवतु सदानघः सर्वजात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य बृन्दावनगतम् जलम् शिरसाधारजाम्यद्य सर्वतीर्थफलात्तरे सर्वाभीष्टार्थसिद्ध्यर्थम् नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रम दुर्भ्रमे वितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविषये समुद्धर गुरो मामग्नरूपम् सदा घवेन्द्रगुरुस्तोत्रम् यः पठेद्भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरजा भवेत् प्रदक्षिण नमस्कृती स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदम् स्तोत्रभष्टोत्तरशतम् जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत्स्तोत्रम् समुच्चार्य गुरोर्बृन्दावनान्तिके दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद्ध्रुवम् परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृद्धिः स्यान्नात्रकार्या विचारणा राजचोरवहाव्याघ्रसर्पनक्रादिपीडनम् न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्मरन्यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत्तस्य सुखम् किञ्चन किन्तु